पार्थिवगुम्रजः न धुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः मधो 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 अमृते अमृतोद्भवे अमृतेश्वरी अमृतवर्षिणी अमृतं श्रावय श्रावय स्वाहा अमृतं भवतु समस्त यातायातवर्ज्यं नैवेद्य सुनवामतो ममरादेहतो निदः दिवेदः नः परिषदति दुर्गाणि विश्वानादेव सिन्धन्तरिताग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोधनि कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुदर्शितरथे नमः अग्ने त्वं पारजानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा ओश्च पृथ्वी बहुला न उर्वे भवातो गायतनगाय संयोः विश्वानि नो दुर्गाः जातवेदस्यन्धनावादुधिरादिवर्षि अग्ने अत्रिवन्मनसा गृह्णानोऽस्माकं बोध्य तनूनां प्रतनादिभगं सहमान उग्रभग्निगं भुवेम परमः सधस्ताते नः परिषदति दुर्गाणि विश्वाक्षावद्देवोऽधिगरितात्यग्निः भग्नादिगमेद्यो अध्वरेषु सनाच्छहोता हव्यस्य सत्सि स्वान्ताग्ने धनवं विप्रयस्वास्मभ्यञ्जनो भगमायजस्व ओभिर्जुष्टमयि ज्योतिषिक्तं तवेन्द्रविष्णारणसञ्चरेम नागस्य भ्रष्टमभिसंवदा नो वैष्णवील्लोक इह मादयन्ताम् आध्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गः प्रचोदयात् समस्त यातायातवर्ज्यं नैवेद्यम् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देहङ्गावस्वं पुरुषानहम् अश्वपूर्वामृतमध्यां हस्तिनादः प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवीर्जुषताम् भाङ्गोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं धृप्तां तर्पयन्तीं पद्मे स्थिरां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभातां यजथा ज्वलन्तीं त्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेश्यतां आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा न दन्तमायान्तराजाश्च भाग्या लक्ष्मीः उपैतवान् देवदशकीर्तिश्च मणिनाथः गर्भोतोऽस्मिराट्टे कीर्तिवर्ध्यं ददातु मे क्षुद्विपादामनां ज्येष्ठावलक्ष्मीर्नादयाम्यहम् अभोजमदमध्यं जहर्वान्निर्नतमे गृहात् गन्धद्वारां दुराधर्षां नित्यपुट्टाङ्गरीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनतः काममानोजिं वाचः सत्यमसीमहि कुशोरां रोममन्नस्य महिश्रीश्वरताम्यतः गर्दमेण प्रजाभूतामीशं भवगर्दमा श्रियं वाचय मे कुले मातरं पद्ममालिनीं पापः सृजन्तस्निग्धानि क्रीडवद मे गृहे
यथ देवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यःकरणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं स्वां विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभिद्यवतु आनो दिवो मृगतः पर्वताता सरस्वती गजदायन्ति यज्ञम् अवन् देवी जुजुषानाशुताति शक्मा नोवागमुसुते शृणोतु वाग्देवी च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणीः प्रचोदयात् समस्त जातवर्ज्यं नैवेद्यम् अवस्थात्रयाणाम् एकीकरणं मूलाधारात् ब्रह्मरन्ध्रपर्यन्तं ब्रह्मरन्ध्रात् मूलाधारपर्यन्तं गजागजरूपेण प्रादक्षिण्यम् तुरीयावस्थानमस्कारः देहशून्यप्रमादृतानिमज्जनं परिहरणम् सत्यमस्ति कर्तव्यम् अकर्तव्यम् औदासीन्यमिति आत्मविलापनं होमः स्वयं तत् गुरुपादुकानिमज्जनं परिपूर्णता ध्यानम् सहस्रदलपङ्कजे सकलधीधरस्मिप्रभम् वराभयकराम्बुजम् विमलगन्धपुष्पाम्बरम् प्रसन्नवदने क्षणम् सकलदेवतारूपिणम् भजे चिरजहंसकम् पदविधानपूर्वम् गुरुम् हंसहंसाय विद्महे परमहंसाय धीमहि तन्नो हंसः प्रचोदयात् गुरुब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः सद्गुरुचरणारविन्दाभ्यां नमः ॐ ऐं ह्रीं क्लीं चामुण्डादेवीच्चे एवं मुहूर्तत्रयं भावनापरः जीवन्मुक्तो भवति जीवन्मुक्तो भवति जीवन्मुक्तो भवति तस्य साधकस्य गुरुदेवतात्मैक्यसिद्धिः तस्य साधकस्य चिन्तितकार्याणि अयत्रेण सिद्ध्यन्ति भद्रं दधातु ॐ शान्तिः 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 ॐ ऐं ह्रीं क्लीं ह्रां ह्रीं ह्रों जय जय चामुण्डे चण्डिके त्रिदशमणिमकुटगौरीरसङ्घट्टितचरणारविन्दे गायत्री सावित्री सरस्वती महाहिहृताभरणे भैरवरूपधारिणी प्रकटितदंष्ट्रोग्रवदने घोरे घोरानने ज्वलज्वल ज्वालासहस्रपरिवृते महाट्टहास बदरीकृतदिगन्धरे सर्वायुधपरिपूर्णे कपालहस्ते गजाजिनो